श्रीकान्तगुरवे नमः। श्रीकरं श्रीधरं श्रीशं कारुण्यामृतवर्षिणं प्रारब्धवपुषोपेतं श्रीकान्तं तं नमाम्यहं। कान्ताकर्षणसंयुक्तं भवतारणपण्डितं सात्विकं सर्वशिष्याणां हृदये वासतत्परम् अन्तःस्थितं सदा तुष्टं शिष्यकोटिसमन्वितं मदापहं मन्दहासं सच्चिदानन्दरूपिणं गुरुमार्गपरं नित्यं दुःखदोषविवर्जितं शिष्यवित्तापहारं तं शुकमार्गानुसारिणं रमणीयकरं दिव्यं सदाचारप्रियं श्रियम् अवधूतं सुचरितं बोधयन्तं सदा मुदा वेदवेदान्तविज्ञाने समयाचारपूर्वकं कर्तुं कारयितुं सर्वं बुद्धिं मे यचलां कुरु। नमस्ते गुरवे तुभ्यं नमस्ते शिष्यवत्सल ज्ञानमार्गे रतिं देहि मतिं च परमात्मनि मरणात् पूर्वमेवैहि जीवन्मुक्तिं प्रदेहिने अन्ते गुरुं स्मरन्नेव गमनं देहि सद्गुरो। श्रीनिवासेन शिष्येन पिता इत्येव भावतः गुर्वष्टकं मुदा भक्त्या समर्पितमिदं मया। ॐ तत्सत्।